पापशमनं हरिशङ्करस्तोत्रं। मत्स्यं नमस्ये देवेशं कूर्मं देवेशमेव च। हयर्शीर्षं नमस्येऽहं भवं विष्णुं त्रिविक्रमं। नमस्ये माधवेशानौ हृषीकेशकुमारिलौ। नारायणं नमस्येऽहं नमस्ते गरुडासनं। जयेशं नरसिंहं च रूपधारं कुरुध्वजं। कामपालमखण्डं च नमस्ये ब्राह्मणप्रियम्। अजितं विश्वकर्माणं पुण्डरीकं द्विजप्रियं। हरिं शम्भुं नमस्ये च ब्राह्मणं स प्रजापतिं। नमस्ये शूलबाहुं च देवं चक्रधरं तथा। शिवं विष्णुं सुवर्णाक्षं गोपतिं पीतवाससं। नमस्ये च गदापाणिं नमस्ये च कुशेशयम्। अर्धनारीश्वरं देवं नमस्ये पापनाशनं। गोपालं च सवैकुण्ठं नमस्ये चापधारिणं। नमस्ये विष्णुरूपं च ज्येष्ठेशं पञ्चमं तथा। उपशान्तं नमस्येऽहं मार्कण्डेयं सजम्बुकं। नमस्ये पद्मकिरणं नमस्ये बडवामुखं। कार्तिकेयं नमस्येऽहं वाल्मीकं शङ्खिनं तथा। नमस्ये पद्मकिरणं नमस्ये च कुशेशयं। नमस्ये स्थाणुमनघं नमस्ये वनमालिनं। नमस्ये लाङ्गलीशं च नमस्येऽहं श्रियः पतिं। नमस्ये च त्रिनयनं नमस्ये हव्यवाहनं। नमस्ये च त्रिसौवर्णं नमस्ये धरणीधरं। त्रिनाचिकेतं ब्रह्माणं नमस्ये शशिभूषणं। कपर्दिनं नमस्ये च सर्वामयविनाशनं। नमस्ये शशिनं सूर्यं ध्रुवं रुद्रं महौजसं। पद्मनाभं हिरण्याक्षं नमस्ये स्कन्दमव्ययं। नमस्येऽहं भीमहंसौ नमस्ये हाटकेश्वरं। सदाहंसं नमस्ये च नमस्ये घ्राणतर्पणं। नमस्ये रुक्मकवचं महायोगिनीश्वरं। नमस्ये श्रीनिवासं च नमस्ये पुरुषोत्तमं। नमस्ये च चतुर्बाहुं नमस्ये च सुधाधिपं। वनस्पतिं मधुपतिं नमस्ये मनुमव्ययं। श्रीकण्ठं वासुदेवं च नीलकण्ठं सदाशिवं। नमस्ये सर्वमनघं गौरीशं लकुटेश्वरं। मनोहरं च कृष्णेशं नमस्ये चक्रपाणिनं। यशोधनं महाबाहुं नमस्ये चाकुशप्रियं। भूधरं छादितगतं सुनेत्रं सुरसंसितं। भद्राक्षं वीरभद्रं च नमस्ये शङ्कुकर्णिनं। वृषभध्वजं महेशं च विश्वामित्रं शशिप्रभं। उपेन्द्रं च सगोविन्दं नमस्ये पङ्कजप्रियं। सहस्रशिरसं देवं नमस्ये कुन्दमालिनं। कालाग्निं रुद्रदेवेशं नमस्ये कृत्तिवाससं। नमस्ये छागलेशं च नमस्ये पङ्कजासनं। सहस्राक्षं कोकनदं नमस्ये हरिशङ्करम्। अगस्त्यं गरुणं विष्णुं कपिलं ब्रह्मवाङ्मयं। सनातनं च ब्रह्माणं नमस्ये ब्रह्मतत्परम्। अप्रतर्क्यं चतुर्बाहुं सहस्रांशु तपोमयं। नमस्ये धर्मराजानं देवं गरुडवाहनं। सर्वभूतगतं शान्तं निर्मलं सर्वलक्षणं। महायोगिनमव्यक्तं नमस्ये पापनाशनं। निरञ्जनं निराकारं निर्गुणं निलयं पदं। नमस्ये पापहर्तारं शरण्यं शरणं व्रजे। एतत्पवित्रं परमं पुराण प्रोक्तत्वगस्तेन महर्षिणा च। धन्यं यशस्यं बहुपापनाशनं संकीर्तनात् स्मरणात् स्पर्शनाच्च। मत्स्यं नमस्ये देवेशं कूर्मं देवेशमेव च। हयर्शीर्षं नमस्येऽहं भवं विष्णुं त्रिविक्रमं। नमस्ये माधवेशानौ हृषीकेशकुमारिलौ। नारायणं नमस्येऽहं नमस्ते गरुडासनं। जयेशं नरसिंहं च रूपधारं कुरुध्वजं कामपालमखण्डं च नमस्ये ब्राह्मणप्रियम् अजितं विश्वकर्माणं पुण्डरीकं द्विजप्रियं हरिं शम्भुं नमस्ये च ब्राह्मणं स प्रजापतिं नमस्ये शूलबाहुं च देवं चक्रधरं तथा शिवं विष्णुं सुवर्णाक्षं गोपतिं पीतवाससं नमस्ये च गदापाणिं नमस्ये च कुशेशयम् अर्धनारीश्वरं देवं नमस्ये पापनाशनं गोपालं च सवैकुण्ठं नमस्ये चापधारिणं नमस्ये विष्णुरूपं च ज्येष्ठेशं पञ्चमं तथा उपशान्तं नमस्येऽहं मार्कण्डेयं सजम्बुकं नमस्ये पद्मकिरणं नमस्ये बडवामुखं कार्तिकेयं नमस्येऽहं वाल्मीकं शङ्खिनं तथा नमस्ये पद्मकिरणं नमस्ये च कुशेशयं नमस्ये स्थाणुमनघं नमस्ये वनमालिनं नमस्ये लाङ्गलीशं च नमस्येऽहं श्रियः पतिं नमस्ये च त्रिनयनं नमस्ये हव्यवाहनं नमस्ये च त्रिसौवर्णं नमस्ये धरणीधरं त्रिणाचिकेतं ब्रह्माणं नमस्ये शशिभूषणं कपर्दिनं नमस्ये च सर्वामयविनाशनं नमस्ये शशिनं सूर्यं ध्रुवं रुद्रं महौजसं पद्मनाभं हिरण्याक्षं नमस्ये स्कन्दमव्ययं नमस्येऽहं भीमहंसौ नमस्ये हाटकेश्वरं सदाहंसं नमस्ये च नमस्ये घ्राणतर्पणं नमस्ये रुक्मकवचं महायोगिनीश्वरं नमस्ये श्रीनिवासं च नमस्ये पुरुषोत्तमं नमस्ये च चतुर्बाहुं नमस्ये च सुधाधिपं वनस्पतिं मधुपतिं नमस्ये मनुमव्ययं श्रीकण्ठं वासुदेवं च नीलकण्ठं सदाशिवं नमस्ये सर्वमनघं गौरीशं लकुटेश्वरं मनोहरं च कृष्णेशं नमस्ये चक्रपाणिनं यशोधनं महाबाहुं नमस्ये चाकुशप्रियं भूधरं छादितगतं सुनेत्रं सुरसंशितं भद्राक्षं वीरभद्रं च नमस्ये शङ्कुकर्णिनं वृषभध्वजं महेशं च विश्वामित्रं शशिप्रभम् उपेन्द्रं च सगोविन्दं नमस्ये पङ्कजप्रियं सहस्रशिरसं देवं नमस्ये कुन्दमालिनं कालाग्निं रुद्रदेवेशं नमस्ये कृत्तिवाससं नमस्ये छागलेशं च नमस्ये पङ्कजासनं सहस्राक्षं कोकनदं नमस्ये हरिशङ्करम् अगस्त्यं गरुणं विष्णुं कपिलं ब्रह्मवाङ्मयं सनातनं च ब्रह्माणं नमस्ये ब्रह्मतत्परम् अप्रतर्क्यं चतुर्बाहुं सहस्रांशु तपोमयं नमस्ये धर्मराजानं देवं गरुडवाहनं सर्वभूतगतं शान्तं निर्मलं सर्वलक्षणं महायोगिनमव्यक्तं नमस्ये पापनाशनं निरञ्जनं निराकारं निर्गुणं निलयं पदं नमस्ये पापहर्तारं शरण्यं शरणं व्रजे। एतत्पवित्रं परमं पुराण प्रोक्तत्वगस्तेन महर्षिणा च धन्यं यशस्यं बहुपापनाशनं सङ्कीर्तनात् स्मरणात् स्पर्शनाच्च। मत्स्यं नमस्ये देवेशं कूर्मं देवेशमेव च हयर्शीर्षं नमस्येऽहं भवं विष्णुं त्रिविक्रमं नमस्ये माधवेशानौ हृषीकेशकुमारिलौ नारायणं नमस्येऽहं नमस्ते गरुडासनं जयेशं नरसिंहं च रूपधारं कुरुध्वजं कामपालमखण्डं च नमस्ये ब्राह्मणप्रियम् अजितं विश्वकर्माणं पुण्डरीकं द्विजप्रियं हरिं शम्भुं नमस्ये च ब्राह्मणं स प्रजापतिं नमस्ये शूलबाहुं च देवं चक्रधरं तथा शिवं विष्णुं सुवर्णाक्षं गोपतिं पीतवाससं। नमस्ये च गदापाणिं नमस्ये च कुशेशयम् अर्धनारीश्वरं देवं नमस्ये पापनाशनं गोपालं च सवैकुण्ठं नमस्ये चापधारिणं नमस्ये विष्णुरूपं च ज्येष्ठेशं पञ्चमं तथा उपशान्तं नमस्येऽहं मार्कण्डेयं सजम्बुकं नमस्ये पद्मकिरणं नमस्ये बडवामुखं कार्तिकेयं नमस्येऽहं वाल्हीकं शङ्खिनं तथा नमस्ये पद्मकिरणं नमस्ये च कुशेशयं नमस्ये स्थाणुमनघं नमस्ये वनमालिनं नमस्ये लाङ्गलीशं च नमस्येऽहं श्रियः पतिं नमस्ये च त्रिनयनं नमस्ये हव्यवाहनं नमस्ये च त्रिसौवर्णं नमस्ये धरणीधरं त्रिणाचिकेतं ब्रह्माणं नमस्ये शशिभूषणं कपर्दिनं नमस्ये च सर्वामयविनाशनं नमस्ये शशिनं सूर्यं ध्रुवं रुद्रं महोजसं पद्मनाभं हिरण्याक्षं नमस्ये स्कन्दमव्ययं नमस्येऽहं भीमहंसौ नमस्ये हाटकेश्वरं सदाहंसं नमस्ये च नमस्ये घ्राणतर्पणं नमस्ये रुक्मकवचं महायोगिनीश्वरं नमस्ये श्रीनिवासं च नमस्ये पुरुषोत्तमं नमस्ये च चतुर्बाहुं नमस्ये च सुधाधिपं वनस्पतिं मधुपतिं नमस्ये मनुमव्ययं श्रीकण्ठं वासुदेवं च नीलकण्ठं सदाशिवं नमस्ये सर्वमनघं गौरीशं लकुटेश्वरं मनोहरं च कृष्णेशं नमस्ये चक्रपाणिनं यशोधनं महाबाहुं नमस्ये चाकुशप्रियं भूधरं छादितगतं सुनेत्रं सुरसंश्रितं भद्राक्षं वीरभद्रं च नमस्ये शङ्कुकर्णिनं वृषभध्वजं महेशं च विश्वामित्रं शशिप्रभम् उपेन्द्रं च सगोविन्दं नमस्ये पङ्कजप्रियं सहस्रशिरसं देवं नमस्ये कुन्दमालिनं कालाग्निं रुद्रदेवेशं नमस्ये कृत्तिवाससं नमस्ये छागलेशं च नमस्ये पङ्कजासनं सहस्राक्षं कोकनदं नमस्ये हरिशङ्करम् अगस्त्यं गरुणं विष्णुं कपिलं ब्रह्मवाङ्मयं सनातनं च ब्रह्माणं नमस्ये ब्रह्मतत्परम् अप्रतर्क्यं चतुर्बाहुं सहस्रांशु तपोमयं नमस्ये धर्मराजानं देवं गरुडवाहनं सर्वभूतगतं शान्तं निर्मलं सर्वलक्षणं महायोगिनमव्यक्तं नमस्ये पापनाशनं निरञ्जनं निराकारं निर्गुणं निलयं पदं नमस्ये पापहर्तारं शरण्यं शरणं व्रजे। एतत्पवित्रं परमं पुराण प्रोक्तत्वगस्तेन महर्षिणा च धन्यं यशस्यं बहुपापनाशनं सङ्कीर्तनात् स्मरणात् स्पर्शनाच्च। मत्स्यं नमस्ये देवेशं कूर्मं देवेशमेव च हयर्शीर्षं नमस्येऽहं भवं विष्णुं त्रिविक्रमं नमस्ये माधवेशानौ हृषीकेशकुमारिलौ नारायणं नमस्येऽहं नमस्ते गरुडासनं जयेशं नरसिंहं च रूपधारं कुरुध्वजं कामपालमखण्डं च नमस्ये ब्राह्मणप्रियम् अजितं विश्वकर्माणं पुण्डरीकं द्विजप्रियं हरिं शम्भुं नमस्ये च ब्राह्मणं स प्रजापतिं नमस्ये शूलबाहुं च देवं चक्रधरं तथा शिवं विष्णुं सुवर्णाक्षं गोपतिं पीतवाससं नमस्ये च गदापाणिं नमस्ये च कुशेशयम् अर्धनारीश्वरं देवं नमस्ये पापनाशनं गोपालं च सवैकुण्ठं नमस्ये चापधारिणं नमस्ये विष्णुरूपं च ज्येष्ठेशं पञ्चमं तथा उपशान्तं नमस्येऽहं मार्कण्डेयं सजम्बुकं। नमस्ये पद्मकिरणं नमस्ये बडवामुखं कार्तिकेयं नमस्येऽहं वाल्हीकं शङ्खिनं तथा नमस्ये पद्मकिरणं नमस्ये च कुशेशयं नमस्ये स्थाणुमनघं नमस्ये वनमालिनं नमस्ये लाङ्गलीशं च नमस्येऽहं श्रियः पतिं नमस्ये च त्रिनयनं नमस्ये हव्यवाहनं नमस्ये च त्रिसौवर्णं नमस्ये धरणीधरं त्रिणाचिकेतं ब्रह्माणं नमस्ये शशिभूषणं कपर्दिनं नमस्ये च सर्वामयविनाशनं नमस्ये शशिनं सूर्यं ध्रुवं रुद्रं महौजसं पद्मनाभं हिरण्याक्षं नमस्ये स्कन्दमव्ययं नमस्येऽहं भीमहंसौ नमस्ये हाटकेश्वरं सदाहंसं नमस्ये च नमस्ये घ्राणतर्पणं नमस्ये रुक्मकवचं महायोगिनीश्वरं नमस्ये श्रीनिवासं च नमस्ये पुरुषोत्तमं नमस्ये च चतुर्बाहुं नमस्ये च सुधाधिपं वनस्पतिं मधुपतिं नमस्ये मनुमव्ययं श्रीकण्ठं वासुदेवं च नीलकण्ठं सदाशिवं नमस्ये सर्वमनघं गौरीशं लकुटेश्वरं मनोहरं च कृष्णेशं नमस्ये चक्रपाणिनं यशोधनं महाबाहुं नमस्ये चाकुशप्रियं भूधरं छादितगतं सुनेत्रं सुरसंशितं भद्राक्षं वीरभद्रं च नमस्ये शङ्कुकर्णिनं वृषभध्वजं महेशं च विश्वामित्रं शशिप्रभम् उपेन्द्रं च सगोविन्दं नमस्ये पङ्कजप्रियं सहस्रशिरसं देवं नमस्ये कुन्दमालिनं कालाग्निं रुद्रदेवेशं नमस्ये कृत्तिवाससं नमस्ये छागलेशं च नमस्ये पङ्कजासनं सहस्राक्षं कोकनदं नमस्ये हरिशङ्करम् अगस्त्यं गरुणं विष्णुं कपिलं ब्रह्मवाङ्मयं सनातनं च ब्रह्माणं नमस्ये ब्रह्मतत्परम् अप्रतर्क्यं चतुर्बाहुं सहस्रांशु तपोमयं नमस्ये धर्मराजानं देवं गरुडवाहनं सर्वभूतगतं शान्तं निर्मलं सर्वलक्षणं महायोगिनमव्यक्तं नमस्ये पापनाशनं निरञ्जनं निराकारं निर्गुणं निलयं पदं नमस्ये पापहर्तारं शरण्यं शरणं व्रजे। एतत् पवित्रं परमं पुराण प्रोक्तत्वगस्तेन महर्षिणा च धन्यं यशस्यं बहुपापनाशनं सङ्कीर्तनात् स्मरणात् स्पर्शनाच्च। मत्स्यं नमस्ये देवेशं कूर्मं देवेशमेव च हयर्शीर्षं नमस्येऽहं भवं विष्णुं त्रिविक्रमं नमस्ये माधवेशानौ हृषीकेशकुमारिलौ नारायणं नमस्येऽहं नमस्ते गरुडासनं जयेशं नरसिंहं च रूपधारं कुरुध्वजं कामपालमखण्डं च नमस्ये ब्राह्मणप्रियम् अजितं विश्वकर्माणं पुण्डरीकं द्विजप्रियं हरिं शम्भुं नमस्ये च ब्राह्मणं स प्रजापतिं नमस्ये शूलबाहुं च देवं चक्रधरं तथा शिवं विष्णुं सुवर्णाक्षं गोपतिं पीतवाससं नमस्ये च गदापाणिं नमस्ये च कुशेशयम् अर्धनारीश्वरं देवं नमस्ये पापनाशनं गोपालं च सवैकुण्ठं नमस्ये चापधारिणं नमस्ये विष्णुरूपं च ज्येष्ठेशं पञ्चमं तथा उपशान्तं नमस्येऽहं मार्कण्डेयं सजम्बुकं नमस्ये पद्मकिरणं नमस्ये बडवामुखं कार्तिकेयं नमस्येऽहं वाल्हीकं शङ्खिनं तथा नमस्ये पद्मकिरणं नमस्ये च कुशेशयं नमस्ये स्थाणुमनघं नमस्ये वनमालिनं नमस्ये लाङ्गलीशं च नमस्येऽहं श्रियः पतिं नमस्ये च त्रिनयनं। नमस्ये हव्यवाहनं नमस्ये चातिसौवर्णं नमस्ये धरणीधरं त्रिणाचिकेतं ब्रह्माणं नमस्ये शशिभूषणं कपर्दिनं नमस्ये च सर्वामयविनाशनं नमस्ये शशिनं सूर्यं ध्रुवं रुद्रं महौजसं पद्मनाभं हिरण्याक्षं नमस्ये स्कन्दमव्ययं नमस्येऽहं भीमहंसौ नमस्ये हाटकेश्वरं सदाहंसं नमस्ये च नमस्ये घ्राणतर्पणं नमस्ये रुक्मकवचं महायोगिनीश्वरं नमस्ये श्रीनिवासं च नमस्ये पुरुषोत्तमं नमस्ये च चतुर्बाहुं नमस्ये च सुधाधिपं वनस्पतिं मधुपतिं नमस्ये मनुमव्ययं श्रीकण्ठं वासुदेवं च नीलकण्ठं सदाशिवं नमस्ये सर्वमनघं गौरीशं लकुटेश्वरं मनोहरं च कृष्णेशं नमस्ये चक्रपाणिनं यशोधनं महाबाहुं नमस्ये चाकुशप्रियं भूधरं छादितगतं सुनेत्रं सुरसंश्रितं भद्राक्षं वीरभद्रं च नमस्ये शङ्कुकर्णिनं वृषभध्वजं महेशं च विश्वामित्रं शशिप्रभम् उपेन्द्रं च सगोविन्दं नमस्ये पङ्कजप्रियं सहस्रशिरसं देवं नमस्ये कुन्दमालिनं कालाग्निं रुद्रदेवेशं नमस्ये कृत्तिवाससं नमस्ये छागलेशं च नमस्ये पङ्कजासनं सहस्राक्षं कोकनदं नमस्ये हरिशङ्करम् अगस्त्यं गरुणं विष्णुं कपिलं ब्रह्मवाङ्मयं सनातनं च ब्रह्माणं नमस्ये ब्रह्मतत्परम् अप्रतर्क्यं चतुर्बाहुं सहस्रांशु तपोमयं नमस्ये धर्मराजानं देवं गरुडवाहनं सर्वभूतगतं शान्तं निर्मलं सर्वलक्षणं महायोगिनमव्यक्तं नमस्ये पापनाशनं निरञ्जनं निराकारं निर्गुणं निलयं पदं नमस्ये पापहर्तारं शरण्यं शरणं व्रजे। एतत्पवित्रं परमं पुराण प्रोक्तत्वगस्तेन महर्षिणा च धन्यं यशस्यं बहुपापनाशनं सङ्कीर्तनात् स्मरणात् स्पर्शनाच्च। इति वामनपुराणे अगस्त्यप्रोक्तं पापशमनं नाम हरिशङ्करस्तोत्रं सम्पूर्णम्।